श्री पिप्पलाद ऋषि कृतसनी स्तोत्रम् यः पुरा नष्ट राज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलाद ऋषि कृतसनी स्तोत्रम् श्री पिप्पलाद ऋषि कृतसनी स्तोत्रम् यः पुरा नष्ट राज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलाद ऋषि कृतसनी स्तोत्रम् श्री पिप्पलाद ऋषि कृतसनी स्तोत्रम् यः पुरा नष्ट राज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं
मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय
श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चरायते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चरायते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चरायते तद्वद् शुद्धिबुद्धिप्रदायिने
य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः
प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च
नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति
पिप्पलादर्शी कृतशनि स्तोत्रम् श्री पिप्पलादर्शी कृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शी कृतशनि स्तोत्रम् श्री पिप्पलादर्शी कृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शी कृतशनि स्तोत्रम् श्री पिप्पलादर्शी कृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु
केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शी कृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णा
वर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम् श्री पिप्पलादर्शीकृतशनि स्तोत्रम् यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम् नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद्
शुद्धि बुद्धि प्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम्। श्री पिप्पलादर्शीकृतशनि स्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वपने तस्मै निजं राज्यं समे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यो भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वद् शुद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो ददाप्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति पिप्पलादर्शीकृतशनि स्तोत्रम्। जो साधक इस पिप्पलादर्शीकृत शनैश्चर स्तोत्र का पाठ करता है शनिदेवजन्य ढैया साढ़े साती या अन्य जो भी शनिजन्य पीड़ा है उन सभी का नाश होता है। इसलिए शनिदेव को प्रसन्न करने के लिए नित्य इस स्तोत्र का पाठ करना चाहिए। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।